उपग्रहमावाहयामि स्थापयामि पूजयामि कुजारिष्टेति सम्प्राप्ते कुज पूजां च कारयेत् कुजध्यानं प्रवक्ष्यामि ऋण रोगपीडोपशान्तये उद्बध्यस्व ऋणरोगपीडोपशान्तये ॐ अग्निर्मो ऊर्ध्वादिवर्तवत्पतिः पृथिव्या अयम् अपागुं रेतागुं सजिन्वति श्रोणाः पृथिवीभुवान् रक्षरानिवेशनि शिक्षानश्रमसप्रथाः क्षेत्रस्य वदनावयगुं देनेव जयामसि रामश्वं पोषयित्रनाथोमडातीदृशे ॐ भोर्भवस्वः अंगारकग्रहे आदिक्ष अंगारकग्रहम् रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्याम्बरधरम् रक्तच्छत्रध्वजरथपताकादिशोभितम् दिव्यवदसमारोहम् मेरुं प्रदक्षिणे कुर्वाणम् किरीटिनं सुखासीनम् पत्नीपुत्रपरिवारसमेतम् गृहमण्डले प्रतिष्ठमस्तनिचरणे सूर्यग्रहस्य दक्षिणदिग्भागे त्रिकोणाकारमण्डले अधिदेवता प्रत्यधिदेवता सहिता पितामहमावाहयामि स्थापयामि पूजयामि उदाष्टेति सम्प्राप्ते बुधपूजां च कारयेत् बुधध्यानं प्रवक्ष्यामि बुद्धिपीडा उपशान्तये ॐ उत्पत्तिस्थाग्ने प्रतिजागृत्येन निष्ठापूर्ते सर्वं प्रजेथामहीं च पुनः पुनर्वत्स्वागतं युवानं वादानं सीत्वैतत्वमेतम् इदं विष्णुं चक्षणे रेखानुदते परं समोषणस्य भागं सुरे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वं पुष्पतो भूत्वा अत्यदिष्टचाङ्गुलम् ॐ भूर्भुवस्वः उदग्रहे आगच्छ उदग्रहम् पीतवर्णम् पीतगन्धम् पीतपुष्पम् पीतमाल्याम्बरधरम् पीतच्छत्रध्वजपताकाशोभितम् दिव्यवदसमारूढम् एवं प्रदक्षिणे कुर्वाणम् किरीटिनं सुखासीनम् पत्नीपुत्रपरिवारसमेतम् गृहमण्डले प्रवेशमस्मिन् सूर्यग्रहस्य ईशान्यदिग्भागे वाहनाकारमण्डले अधिदेवता